श्रीरङ्गनाथपादुकासहस्रं पद्धति 3 प्रभावपद्धतिः अनुष्टु वन्दे तद्रङ्गनाथस्य मान्यं पादुकयोर्युगम् उन्नतानामवनतिर्नदानां यत्र चोन्नतिः वसन्ततिलकम् निःशेषमम्बरतलं यदि पत्रिका स्यात् सप्तार्णवी यदि समेत्य मषीभवित्री वक्ता सहस्रवदनः पुरुषः स्वयं चेल्लिख्येद रङ्गपतिपादुकयोः प्रभावः वेदोपबृंहणकुतूहलिना निबद्धं विश्वम्भराश्रुतिभवेन महर्षिणा यत् व्यासेन यच्च मधुसूदनपादरक्षे द्वे चक्षुषी त्वदनुभावमवेक्षितुं नः प्रत्यक्षयन्ति परिशुद्धधियो यथावद्रामायणे रघुपुरन्दरपादरक्षे शश्वत्प्रपञ्चितमिदं परयैव वृत्त्या संक्षेपविस्तरदशासु तवानुभावम् अल्पश्रुतैरभिजनैरनुमीयसे त्वं रङ्गेशपादुनियतं निगमोपगीता सारं तदर्थमुपबृंहयितुं प्रणीतं रामायणं तव महिम्नियतः प्रमाणम् शार्दूलविक्रीडितम् तिष्ठन्तुश्रुतयस्ततोऽपि महितं जागर्ति तत्पादुके तत्तादृक्प्रधनायतावकगुणग्रामाय रामायणं यस्यासीदरविन्दसम्भववधूमञ्चीरसिञ्चारवस्पर्धा दुर्धर पादबद्धभणतिर्वल्मीकजन्माकविः भक्तिप्रह्व पुरप्रभञ्चनजडा वाडीसनीडस्फुरच्चूडारग्वधवासना परिमलस्त्याने स्तुमः पादुके रङ्गक्षोणिभृदङ्घ्रिपद्मयुगली पूर्णप्रपत्तेः फलं निश्चिन्वन्ति विपश्चिदशमधना नित्यं यदुत्तंसनम् माधर्माधवपादुके तव गुणान् कस्थोदुमस्तोकधीः कोडीरेषु यदर्पणप्रणयिनां सेवाक्षणे स्वर्गिणाम् अन्योन्यं क्षिपतामहं प्रथमिका सम्मर्दकोलाहलं विश्वक्सेन विहारवेत्रलतिका कम्पश्चिराल्लुम्बति योषिद्भूतदृशन्त्यपोठशकटस्थेमानि वैमानिकस्रोतस्विन्युपलम्भनानि भसिदोदञ्चत्परीक्षिन्ति च दूत्यादिष्वपि दुर्वचांसि पदयो कृत्यानि मत्वेव यद्धत्ते तत्प्रणयं तदेव चरणत्राणं वृणे रङ्गिणः वन्दे तन्मधुकैडभारिपदयोर्मित्रं पदत्रद्वयं यत्तद्भक्तिभरानतेन शिरसा यत्र क्वचिद्बिभ्रति द्वित्रब्रह्मविनाडिकावधिपदव्यत्यासशङ्काभरत्रासोत्कम्प दशाविसंस्थूलधृतिस्त्रैविष्टपानां गणः पद्माकान्तपदान्तरङ्गविभवोद्रिक्तं पदत्रं भजे
यद्भक्त्या नमतां त्रिविष्टपसदां चूडापदेष्वर्पितं नित्यापीदनखेन्दुदीधिधिसुधा सन्धोहमुच्चैर्वमत्यन्तर्नूनममान्दमन्तिकलगच्चेषा पडच्छत्मना तद्विष्णोः परमं पदत्रयुगलं त्रय्यन्तपर्यन्तकं चिन्तातीतविभूतिकं विदरदुःश्रेयांसि भूयांसि नः यद्विक्रान्तिदशासमुद्धितपदप्रस्यन्ति पादस्विनी सख्येनेव सदा न तस्य तनुदे मौलौ स्थितिं शूलिनः अम्बुन्यम्बुनिधेरनन्यगतिभिर्मीनैः कियद्गम्यते क्लेशेनापि कियद्व्यलङ्किरभसोत्तुङ्गैः प्लवङ्गेश्वरैः विज्ञादा कियदी पुनः क्षुधिभृदा मन्देन गम्भीरदा किं तैः केशवपादुका गुणमहां बोधेस्तटस्था वयम् मालिनी पदकमलरजोभिर्वासिते रङ्गभर्तुः परिचितनिगमान्ते पादुके धारयन्तः अविदितपरिपाकं चन्द्रमुत्तं सयन्ते परिणतभुवनं तत्पद्ममध्यासदेवा सकृतविभुवनेऽस्मिन् शार्ङ्गिणः पादुके त्वां मनुजमनुवहन्तं देहबन्धव्यपाये उपचरति यथार्हं देववर्गस्त्वदीयः सदुनियमितभृत्यो जोषमास्ते कृतान्तः पदसरसिजमेदत्पादुके रङ्गभर्तुः प्रतिनिधिपदवीं ते गाहते स्वेन भूम्ना तदिदमपरथा चेत्तिष्ठतस्तस्य नित्यं कथमिव विदितार्थास्त्वां भजन्ते महान्तः श्रुतिशिरसि निगूढं कर्मणां चोदितानां त्वदवधिविनिवेशं नाधिगन्तुं क्षमाणां परिहसति मुरारेः पादुके बालिशानां पशुवधपरिशेषान् पण्डितो नाम यज्ञान् जनयितुमलमर्घ्यं दैत्यजित्पादरक्षे नमतिमहदि देवे नागसिन्धोर्विशीर्णाः मुहुरहिपदिचूडा मौलिरत्नाभिखादात् परिणतलकिमानः पादसा मूर्मयस्ते पदसरसिजयोस्त्वं पादुके रङ्गभर्तुर्मनसि मुनिजनानां मौलिभागे श्रुतीनां वचसि च सुकवीनां वर्तसे नित्यमेका तदिदमवगतं ते शाश्वतं वैश्वरूप्यम् परिसरविनतानां मूर्ध्नि दुर्वर्णपङ्क्तिं परिणमयसि शौरेः पादुके त्वं सुवर्णं कुहकजनविदूरे सत्पथे लब्धवृद्धे खनु खलु विदितस्ते कोऽप्यसौ धातुवादः बलिमथनविहाराद्वर्धमानस्य विष्णोरखिलमधिपदद्भिर्विक्रमैरप्रमेयः अवधिमनधिगच्छन् पापराशिर्मदीयः समजनिपदरक्षे सावधिस्त्वन्महिम्ना तडभुवि यमुनायास्तस्तुषीयनिवेशाद्भजति निगमशाखा वैभवं नीपशाखा
पदकमलयुगं तत्पादुके रङ्गभर्तुस्त्वयि भजति विभूतिं पश्य शाखानुशाखाम् शिरसि विनिहितायां भक्तिनम्रैर्भवत्यां सपदि तनुभृतस्तामुन्नतिं प्राप्नुवन्ति मधुरिपुपदरक्षे यद्वशे नैव तेषामनितरसुलभं तद्धामहस्तापचेयम् सकृतविभुवनेऽस्मिन् शार्ङ्गिणः पादुके त्वामुपनिषदनुकल्पैरुत्तमाङ्गैर्दधानाः नरकमिव महान्तो नागमुल्लङ्घयन्तः परिषदि निविशन्ते प्राक्तनानां गुरूणाम् शमदमगुणदान्तो दन्तवैदेशिकानां शरणमशरणानां मादृशां माधवस्य पदकमलमिदं ते पादुके रक्ष्यमासीदनुदयनिधनानामागमानां निधानम् परिचितपदपद्मां पादुके रङ्गिणस्त्वां त्रिभुवनमहनीयां सादरं धारयन्तः निजशिरसि निलीनं देवीं मन्दारमाल्यं निगमपरिमलैस्ते वासयन्तीव देवाः कनकसरिदनूपे कल्पवृक्षस्य भूष्णोः पदकिसलयलग्ना पादुके मञ्जरी त्वं परिणतिमधुराणां या फलानां सवित्री वहसि निगमवृन्दैः सम्पदं षट्पदानां परिकलयसि चेन्मां पद्मवासा निषेव्ये पदकमलयुगे त्वं पादुके रङ्गभर्तुः अविदितनिगमानां नूनमस्मादृशानामखडितखडनीते शक्तिराविष्कृता स्यात् हरिणि श्रुतिशतशिरश्चूडापीडे निपीडयितुं क्षमे दुरितसरिदामोखानेदानमोखविसर्पिणः क्रमपरिणमद्वेधश्रेणीचिकामणिकट्टनान्मसृणिततले रङ्गक्षोणीभृतो मणिपादुके जगज्जननरक्षणक्षपणसङ्गिनो रङ्गिणः पवित्रतममाद्रिये भगवतः पदत्रद्वयं शिवत्वकरणक्षमत्रिदिवसिन्धुसम्बन्धिनं प्रधाव्यचरणं निजं प्रणिदधाति यत्र प्रभुः यदध्वरभुजां शिरः पदयुगं च रङ्गेशिदुर्दृढं कडयितुं क्षमं भवति शेषशेषित्वदः शिरस्त्रमिदमस्तु मे दुरितसिन्धुमुष्टिन्धयं कथध्वविहदि क्षमं किमपि तत्पदत्रद्वयम् समुत्क्षिपति चेतसि स्थिरनिवेशिता तावकी मुकुन्दमणिपादुके मुहुरुपासना वासना उदर्कपरिकर्कशानुपरिपर्वणा कर्विता ननर्थशतगर्भिता नमरशम्भली विभ्रमान् विगाहन्ते रङ्गक्षितिपदिपदत्रायणि सहृद्वहन्तस्त्वामन्तर्विनिहितकुचेलव्यतिकराः मदोद्धामस्तम्भे रमकरडनिर्यन्मधुच्छरी परिवाहप्रेम्खद्भ्रमरमुखरामं गणभुवम् वसन्तमालिका अधिदैवतमापतत्सु कल्पेष्वधिकारं भजदां पितामहानां
अभिरक्षदुरङ्गभर्तुरेषा करुणा काचन पादुकामयी नः ध्रुवमिन्द्रियनागशृङ्खला वा निरयद्वारनिवारणार्गला वा अनयापपदाधिरोहणी वा मम रङ्गेशविहारपादुके त्वम् शरणागतसार्थवाहशीलां श्रुतिसीमन्तपदप्रसादनार्हाम् अधिरङ्गमुपास्महे मुरारेर्महनीयां तपनीयपादुके त्वाम् इह ये भवतीं भजन्ति भक्र्या हृदिनः केशवपादुके नियुक्ताः कथयाम्बतिरोहितं तृतीयं नयनं त्रीणि मुखानि वा किमेषाम् मधुवैरिपरिग्रहेषु नित्यं क्षमया त्वं मणिपादुके समेता तदभिक्षमसेन किं परेषां त्रिदशाधीश्वरशेखरे निवेशम् द्वितयं प्रदीयन्ति रङ्गभर्तुः कदिचित् काञ्चनपादुके शरण्यम् अभयान्वितमग्रिमं करं वा भवती शेखरिदं पदाम्बुजं वा भरदाश्वसनेषु पादशब्दं वसुधाश्रोत्रसमुद्भवो मुनीन्द्रः पठति त्वयि पादुके ततस्त्वं नियतं रामपदादभिन्नभूमा मकुडेषु निविश्य दिक्पदीनां पदमेव प्रतिपद्य रङ्गभर्तुः परिरक्षसि पादुके पदं त्वं क्व नु भिद्येद गरीयसां प्रभावः जगदामभिरक्षणे त्रयाणामधिकारं मणिपादुके वहन्त्योः युवयोः परिकर्मकोटिलग्नं चरणद्वन्द्वमवैमि रङ्गभर्तुः पदरक्षिणि वत्सलानिकामं रघुवीरस्य पदाम्बुजादपि त्वं यदसौ भरदस्त्वयांशवत्वान्न पुनस्तादृशमन्वभूद्वियोगम् अभिगम्य मुकुन्दपादुके त्वामपनीता तपवारणैशिरोभिः हरितां पदयो दुरापमन्यैरनखच्छायमवान् पुवन्ति भोगम् अपहाय सितासितानुपायानरविन्दे क्षणपादुके महान्तः त्वदनन्यतया भजन्ति वृत्तिं त्वदसाधारणभोगसाभिलाषाः प्रणमन्ति न वा विधेर्विपाकाद्य इमे रङ्गनरेन्द्रपादुके त्वाम् उपजातमनुत्तमाङ्गमेषामुभयेषामपि चित्रमुत्तमाङ्गम् तव केशवपादुके प्रभावो मम दुष्कर्म च नन्वनन्दसारे नियमेन तथापि पश्चिमस्य प्रथमेनैव पराभवं प्रदीमः रथोद्धता अस्त्रभूषणतयैव केवलं विश्वमेतदखिलं बिभर्ति यः अक्लमेन मणिपादुके त्वया सोऽपि शेखरतयैव धार्यते रामपादसहधर्मचारिणीं पादुके निखिलपादकच्छिदं त्वामशेषजगदामधीश्वरीं भावयामि भरताधिदेवता
चूडाकपालव्यधिशङ्गदोषं विमोचयिष्यन्निव विष्णुपद्याः कृदा दरकेशवपादरक्षे बिभर्ति बालेन्दुविभूषणस्त्वाम्। उपजाति त्वयैव नित्यं मणिपादरक्षे राजन्वदी सृष्टिरियं प्रजानां स्त्रीराज्यदोषप्रशमाय नूनं निर्दिश्यसे नाथविशेषणेन बिभर्षि नित्यं मणिपादुके त्वं विश्वम्भरं धाम निजेन भूम्ना तवानुभावश्चुलगीकृतोऽयं भक्तैरजस्रं भवतीं दधानैः परस्य पुंसः पदसन्निकर्षे तुल्याधिकारां मणिपादुके त्वाम् उत्तंसयन्ति स्वयमुत्तमाङ्गैः शेषाः समं शेषगरुत्मदाद्याः मुकुन्दपादाम्बुजधारिणि त्वां मोहादनुत्तंसयतां जनानां मूर्ध्नि स्थिता दुर्लिपयो भवन्ति प्रशस्तवर्णावलयस्तदीयाः भूमिश्रुतीनां भुवनस्य धात्री गुणौरनन्दा विपुला विभूत्या स्थिरा स्वयं पालयितुं क्षमानः सर्वं सहा शौरिपदावनित्वम् स्थैर्यं कुलक्षोणिभृतां विदत्से शेषादयस्त्वां शिरसा वहन्ति पदप्रसूदा परमस्य पुंसः पृथ्वीमहिम्ना मणिपादुके त्वम्। इन्द्रवज्र दैत्याधिपानां बलिनां किरीडा निक्षेपणं ते यदि नाभ्यनन्दन् रङ्गेशपादावनि रङ्गधाम्नः सोपानदां प्राप्य वहन्त्यमी त्वाम् शेषो गरुत्मान्मणिपादपीठी त्वं चेदि पादावनि विश्वमान्याः तुल्याधिकारा यदि किन्तु सन्तस्त्वामेव नित्यं शिरसा वहन्ति। उपजाति परस्य पुंसः परमं पदं तद्बिभर्षि नित्यं मुनिपादुके त्वम् अन्यादृशां व्योमसदां पदानि त्वय्यायतन्ते यदिदं न चित्रं पादौ मुरारे शरणं प्रजानां तयोस्तदेवासि पदावनित्वं शरण्यतायास्त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेका अन्येषु पद्मा कमलासनाद्यै रङ्गेषु रङ्गाधिपदे श्रुतेषु पदावनित्वामधिगम्यजातं पदं मुरारेरधिदैवतं नः क्षणं सरोजे क्षणपादुके ह्यः कृदाधरः किं कुरुते भवत्याः अकिञ्चिनस्यापि भवन्ति शीघ्रं भ्रूकिङ्करास्तस्य पुरन्दराद्याः वहन्ति ये माधवपादुके त्वामुह्यन्त येदे दिवि निर्विकादाः हंसेन नित्यं शरदभ्रभासा कैलासगौरेण कगुत्मदावा रुद्रं शिदो देवगणः स रुद्रः पद्मासनं सोऽपि च पद्मनाभं सत्वामनन्दो न पुनस्त्वमन्यं क एष पादावनिदे प्रभावः परस्य धाम्नः प्रतिपादनार्हां
वदन्ति विद्यां मणिपादुके त्वां यतस्तवैवाधिगमे प्रजानां दूरी भवत्युत्तरपूर्वमंहः धन्या मुकुन्दस्य पदानुषङ्गाद्धनीयदा येन समर्चिता त्वं वासस्तदीयो मणिपादरक्षे लक्ष्म्यालकामप्यधरीकरोति पदेन विष्णोः किमु ते दरेषां विसृज्य सङ्गं समुपासदे त्वां करोषि तान् किं त्वमपेदकामान् कालेन पादावनि सत्यकामान् इन्द्रवज्र अभ्यासयोगेन निगृह्यमाणैरन्तर्मुखैरात्मविदो मनोभिः मादस्त्वया गुप्तपदं प्रभावादन्वेषयन्त्यागमिकं निधानम् उपजाति मूर्ध्ना ददानां मणिपादुके त्वा मुत्तंसिदं वा पुरुषं भवत्या वदन्ति केचिद्वयमामनामस्त्वामेव साक्षादधिदैवतं नः गीति मूर्ध्ना सदा मधस्ता दुपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीमवयन्ति पादुके भवतीम् इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे प्रभावपद्धतिस्तृतीया।